श्रीकृष्णाण्डी इ श्रीकृष्णाष्टकं वसुदेवसुतं देवाकं सचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अत सी पुष्पसङ्काशं हारानुपूरशोभितं रत्नकङ्कनकेयूरं कृष्णं वन्दे जगद्गुरुम् कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिहिज्ञावचूडाग्नं कृष्णं वन्दे जगद्गुरुम् उत्पुल्लपद्मप्रत्यक्षं नीलाजिमूतसन्निभम् यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् आवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोप् गोपिकानां कुचद्वन्दा कुम्कुमाङ्कितवक्षसम् श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम् श्रीवत्साखं महोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकमिदं पुण्यं प्रातर्दुताय यपटेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति इति श्रीकृष्णाष्टकं सम्पूर्णं श्रीकृष्णस्तुतिः कस्तूरीतिलकं ललाटफलके वक्षस्तले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कनम् सर्वाङ्गे हरिचन्दनं च कलयस्कण्ठे च मुक्तावलिं गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः आदौ देवकी देवि गर्भजननं गोपीगृहे वर्दनम् मायापूतनजीवितापहरणं गोवर्धनोद्धारणम् कंसच्चेदनकौरवादिहननं कुन्तीसूतान्पालनम् ह्येतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम् इति श्रीकृष्णस्तुतिः सम्पूर्णम्